नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायाणं नमो लोये सव्वसागुणं एषो पञ्चनमुक्कारो सव्वपावप्रणाशनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम्